ऋष्यशृङ्गोपाख्यानम् एतच्छ्रुत्वा रः सूतो राजानमिदमब्रवीत् ऋत्विग्भिरुपदिष्टोऽयं पुरावृत्तो मया श्रुतः सनत्कुमारो भगवान् पूर्वं कथितवान् कथाम् ऋषीणां सन्निधौ राजंस्तव पुत्रागमं प्रति काश्यपस्य तु पुत्रोऽस्ति विभण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातस्तस्य पुत्रो भविष्यति सवने नित्यसमृद्धो मुनिर्वनचरः सदा नान्यं जानाति विप्रेन्द्रो नित्यं पित्रानुवर्तनात् द्वैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः लोकेषु प्रदितं राजन् विप्रैश्च कथितं सदा तस्यैवं वर्तमानस्य कालः समभिवर्तते अग्निं शुश्रूषमाणस्य पितरं च यशस्विनम् एतस्मिन्नेव काले तु रोमपादः प्रतापवान् अंगेषु प्रदितो राजा भविष्यति महाबलः तस्य व्यतिक्रमाद्राज्ञो भविष्यति सुदारुणा अनावृष्टिः सुघोरा वै सर्वभूतभयावहा अनावृष्ट्यां तु वृत्तायां राजा दुःखसमन्वितः ब्राह्मणांश्रुतवृद्धांश्च समानीय प्रवक्ष्यति भवन्तः श्रुतधर्माणो लोकचारित्रवेदिनः समादिशन्तु नियमं प्रायश्चित्तं यथा भवेत् वक्ष्यन्ति ते महीपालं ब्राह्मणा वेदपारगाः विभण्डकसुतं राजन् सर्वोपायैरिहानय आनीय च महीपाल ऋष्यशृङ्गं सुसत्कृतं प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते केनोपायेन वै शक्यमिहानेतुं स वीर्यवान् ततो राजा विनिश्चित्य सह मन्त्रिभिरात्मवान् पुरोहितममात्यांश्च ततः प्रेष्यति सत्कृतान् ते तु राज्ञो वचः श्रुत्वा व्यधिता विनताननाः न गच्छेम ऋषिर्भीता अनुनेष्यन्ति तं नृपं वक्ष्यन्ति चिन्तयित्वा ते तस्योपायांश्च तत्क्षमान् आनेष्यामो वयं विप्रं न च दोषो भविष्यति एवमङ्गाधिपेनैव गणिकाभिर्ऋषः सुतः आनीतो वर्षयद्देवः शान्ता चास्मै प्रदीयते ऋष्यशृङ्गस्तु जामाता पुत्रांस्तव विधास्यति सनत्कुमार कथितमेतावद्व्याहृतं मया अतः हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत यथार्ष्यशृङ्गस्त्वानीतो विस्तरेण त्वयोच्यताम् इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 9 सर्गः।